सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमस्य दशकस्य अष्टमः श्लोकः। चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ। पदच्छेदः। चतुर्युगाणां च सहस्रम् एवं त्वयि प्रसुप्ते पुनः अद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत् त्वां किल विश्वनाथ। अन्वयः। हे विश्वनाथ, त्वयि अद्वितीये चतुर्युगाणां सहस्रम् एवं प्रसुप्ते सति पुनः कालाख्यशक्तिः प्रथमप्रबुद्धा त्वां प्राबोधयत् च किल। सप्तमे श्लोके भगवतः रात्रिवृत्तम् उपवर्ण्य अनन्तरम् अहरारम्भचेष्टितं वर्णयितुम् उपचक्रमाणः कविः प्रथमं कालाख्यशक्तेः भगवन्नियोगानुष्ठानप्रकारम् आह। सप्तमे श्लोके अस्माभिः ज्ञातं यत् प्रलयावसाने मां प्रबोधय इति भगवान् कालाख्यशक्तिम् आदिष्टवानिति। सा भगवन्तं प्राबोधयत्वा इति पश्यामः। हे विश्वनाथ, चतुर्दशानां लोकानां नाथ, जगन्नाथ, हे सर्वेश्वर, त्वयि अद्वितीये, त्वयि भगवति विष्णौ अद्वितीये, अविद्यमानः द्वितीयः यस्य तस्मिन् न विद्यते द्वितीयः यस्मात्, द्वितीयरहितः केवलः, द्वयोः पूरणं द्वितीयम्। भगवान् विष्णुः अद्वितीयोऽस्तीति वयं जानीमः। अत्र प्रलये भगवति विष्णो प्रसुप्ते सति सर्वेऽपि प्रसुप्ताः बभूवुः। न कस्यचिदपि जाग्रदवस्था समजनि। अतः द्वितीयः इति कोऽपि न आसीदिति दर्शयितुम् अद्वितीयः इति प्रयोगः। त्वयि अद्वितीये चतुर्युगाणां सहस्रम् कृतत्रेत द्वापर कलि संज्ञितानां चतुर्णां युगानां सहस्रम् कृतादीनां चतुर्णां युगानां सहस्रं यावत् कालाध्वनोरत्यन्तसंयोगे इति सूत्रेण अत्यन्तसंयोगे द्वितीया विभक्तिः। चतुर्युगाणां सहस्रम् अर्थात् प्रलयावसानपर्यन्तम् एवम् उक्तप्रकारेण प्रसुप्ते सति, त्वयि प्रसुप्ते सति, योगनिद्राम् अवलम्ब्य स्थिते सति, प्रकर्षेण सुप्ते सति, आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा सन् प्रसुप्ते सति, पुनः अनन्तरं प्रलयावसाने कालाख्यशक्तिः, कालशक्तिः प्रथमप्रबुद्धा, प्रथमं प्रबुद्धा, आद्यं प्रथमं प्रबुद्धा, भगवतः प्रबोधात् पूर्वमेव परित्यक्तनिद्रा सती, जागरिता सति, स्वापरहिता सति, त्वां प्राबोधयच्च किल, भगवन्तं प्रबोधितवती च, भगवदाज्ञानुसारं दासीव प्रथमप्रबुद्धा कालाख्यशक्तिः प्रभुं भगवन्तं प्रबोधयति। प्रपूर्वकात् बुध धातोः ण्यन्तात् लङ्लकारे परस्मैपदे प्रथमपुरुषे एकवचनं रूपम्। प्राबोधयच्च किल, किल
इत्ययं प्रसिद्धौ केवलपुराणप्रसिद्धिं द्योतयति। भागवते तृतीये स्कन्धे अष्टमे अध्याये श्लोकोऽस्ति। चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्ययासादितकर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे। भगवान् चतुर्युगानां सहस्रम् अप्सु जलेषु स्वया स्वया चिच्छक्त्या सह स्वपन् उदीरितया कालाख्यया स्वशक्त्या आसादितकर्मतन्त्रः स्वीकृतकर्म स्वभावः स्वदेहे स्वशरीरे अपीतान् निलीनान् लोकान् ददृशे लोकान् दृष्टवान्। अन्तिमपादद्वयस्य प्रतिपादनं नारायणीये अग्रिमे श्लोके भवति। विष्णौ एवं चतुर्युगानां सहस्रं योगनिद्रां समाश्रित्य स्थितवति सति भगवतः कालाख्यशक्तिः प्रथमं प्रबुद्धा भगवन्तं प्राबोधयत्। चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। धन्यवादः।